ओम ऐं ह्रीं क्लीं भूर्भुवः स्वहं तत्सवितुर्वरेण्यं देवश्चरिमेः धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणेश्वरो गणाध्यक्षो गणराज्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणमूर्ते गणपति गणत्राता गणजयः गणनाथो गणक्रीडो गणदेवो गणाधिपः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवस्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणाधिराटगणराटगणगताङ्गो गणाङ्गो गणदैवतं स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणबन्धु गणसुहृद्गणप्रदः गणप्रियसखः सस्मद्गणप्रियसौहृदः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणप्रियरतो गणप्रीतिवर्धनः गणमण्डलमध्यस्थो गणकेलीपरायणः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणाग्रणीं गणेशानगणगीतो गणोच्चयः गण्यो गणितो गणसेनो गणोतः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणभीतिप्रमुद्रो गणभीत्यापारकः गणनार्भो गणप्रौढो गणभर्ता गणप्रभुः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणसेनो गणजरो गणप्राज्ञो गणैकराट् गणाग्रजो गणरामाजा गणपालनतत्र स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणजित् गणगर्भस्थो गणप्रणमानसः गणगर्भपरिहर्ता गणो गणनमस्कृतः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणार्चिताङ्गिरिगणो गणरक्षणकृतः सदा गणजाता गणगुरुगणप्रणेतत्र स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणागणपरित्राता गणाधिरणोत्तरः गणसेतो गणरथो गणकेतो गणाग्रहः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणहेतो गणग्राहे गणानुग्रहकारकः गणागणपुर्गणागणः वरप्रदः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणस्तुतो गणप्राणो गणसर्वस्वदायकः गणवल्लभूर्तिस्या गणभूते गणेश्वरः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणसौख्यप्रदाता च गणदुःखप्रणासनः गणप्रतितरामाजा गणाभीष्टकरसदः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा ओम तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणमान्यो गणख्यातो गणविदो गणोत्कटः गणपालो गणपरगणगौरवदायकः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणगज्जनसन्तुष्टो गणसत्यमेकसदा गणराजो गणस्त्रीदो गणाभयङ्करक्षणात् स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गणमुहूर्तां शक्तस्य गणसैन्यपुरस्परः गुणातीतो गणमयो गणस्त्रियः विभागत्कुरुत्तः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गुणे गुणा गुणधर गुणसारि गुणप्रियः गुणपूर्णो गणामृतो गुणपो गुणदोरगः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ओम ऐं कैय्यलघ्रीं क्लीं वसाकालरीं सौः सकालानीं त्रीं गुणा गुणभवगमनशरीरो गुणमण्डितः गुणसरस्ता गुणेशानो गुणेशादो गुणेश्वरः स्वाहा ओम ऐं ह्रीं क्लीं
भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ ऐं कैलरीं क्लीं गणनायकाय गणदैवताय गणाध्यक्षाय धीमहि गुणशरीराय गुणमण्डिताय गुणेशानाय धीमहि गुणा